सर्वेभ्यः नमो नमः। प्रिय विद्यार्थिनः, अद्य वयं भर्तृहरि विरचितं नीतिशतकम् अस्ति तस्य सामान्य परिचय विषये चर्चां कुर्वन्तः आस्म। अद्य कुर्मः। पूर्व वीडियो मध्ये अस्माकं कवेः रचना विषये सामान्य चर्चा कृता आसीत्। तस्मिन्नेव प्रसंगे तस्य शेषं भागमध्ये वयं पठामः। कवेः कृतित्वम्। आचार्य भर्तृहरिः यः महाकवि अस्ति, तस्य कृतित्वम् अर्थात् कां कृतिं कृतवान्, तस्य रचना काः रचनाः सन्ति, तेन मुक्तक काव्यत्रयं लिखितम्। पूरे वीडियो मध्ये अस्माभिः चर्चा कृता। मुक्तकानि कानि भवन्ति? एकं नीतिशतकम्, एकं शृङ्गारशतकम्, वैराग्यशतकम् एकम्। व्याकरणशास्त्रस्यापि एकं काव्यं लिखितं, वाक्यपदीयम्। वस्तुतः एतानि चत्वारि काव्यानि मुख्यानि सन्ति, अन्यानि अपि मिलन्ति। एतानि मुख्यतया स्मर्यन्ते। नीतिशतके प्रतिपाद्य श्लोकाः लोकव्यवहारोपयोगिनः विद्यन्ते। कश्चित् मनुष्यः एतान् श्लोकान् पठित्वा नैतिक सिद्धान्तान् सद्गुणान् च स्वजीवने समाचर्य सत्पुरुषः भवितुं शक्नोति। प्रिय विद्यार्थिनः, एतस्मिन् समये प्रायः जनेषु अनैतिकता दृश्यते। सर्वेपि व्यभिचारिणः सञ्जाताः। अधिकांशतः न पितरं प्रति दायित्वं वहन्ति जनाः, न मातरं प्रति, न समाजं राष्ट्रं प्रति, केवलं स्वार्थलुब्धाः सञ्जाताः। एतस्मिन् व्यभिचारमये काले नीतिशतकस्य भवतां पाठ्यक्रमे चयनं दूरदर्शितायाः एकम् उदाहरणमस्ति। संस्कृतसाहित्ये नीतिकाव्यानि बहु महत्वपूर्णानि सन्ति। एतेषु सर्वविधं ज्ञानं विज्ञानं निहितमस्ति। संस्काराः सन्ति, भारतीय संस्कृतिः संरक्षिता अस्ति, नैतिकगुणाः अत्र सन्ति। नीतिशतकमिदं मुक्तकाव्यं विद्यते। कविना बहुविधाः प्रसंगाः सुवर्णिताः। एतस्मिन् नीतिशतके सद्गुणमहिमा, नीचजनस्य दुष्टता, मूर्खजनस्य जडता, विद्यामहत्त्वं, विवेकहीनजनस्य अधोगतिः, धनस्य महत्ता, सत्संगतेः महत्त्वं, परोपकारस्य महत्त्वं च। एते विषयाः अत्र मुख्यतया सुवर्णिताः सन्ति। नीतिशतकमिदं सर्वश्रेष्ठं नीतिप्रधानम् उपदेशात्मकं व्यावहारिकं च अस्ति। एतत् नीतिशतकं वर्तमानसमयेपि पूर्वदेव प्रासङ्गिकमस्ति। यथा एतस्य पूर्वं महत्ता आसीत्, तद्वदेव इदानीमपि एतस्य प्रासङ्गिकता सम्यक् तया प्रतिभाति। रचनेयं संस्कृतसाहित्यस्य अमूल्यनिधिस्वरूपा विद्यते। इयं रचना संस्कृतसाहित्यस्य अमूल्यनिधिः, यस्य मूल्यमेव कर्तुं न शक्यते, तादृशः निधिः अस्ति, कोशः अस्ति, ज्ञानकोशः अस्ति। सत्यमुक्तं, जयन्ति ते सुकृतिनो रससिद्धाः कवीश्वराः, नास्ति येषां यशः काये जरामरणजं भयम्। ते सुकृतिनः पुण्यशालिनः, रससिद्धाः, रसप्रयोगे सफलाः, कवीश्वराः, कवीनां श्रेष्ठाः, कविश्रेष्ठाः, जयन्ति, जयं लभन्ते,
येषाम यशः काये, येषाम यश रूपी शरीरे जरा मरणजम भयम नास्ति। जराजम भयम, मरणजम भयम, भयम एतदेव अस्ति। वृद्धावस्था एकं भयम अस्ति, मृत्यु एकं भयम अस्ति। तो न वृद्धावस्थायाः भयम अस्ति, न मृत्यु संबंधी भयम अस्ति। तादृशाः पुण्यशालिनः रसप्रयोगे सिद्धाः कविश्रेष्ठाः जयन्ति, जयं प्राप्नुवन्ति। प्रिय विद्यार्थिनः, एतस्मिन् नीति शतके काश्चन सूक्तयः अपि सन्ति। यथा न तु प्रतिनिविष्ट जनमूर्ख न तु प्रतिनिविष्ट मूर्ख जनचित्तमाराधे। यह मिथ्या अहंकारे विमूढ़े अस्ति तादृशं जनम, तादृश जनस्य चित्तं न आराधयेत्, संतुष्टं कर्तुं न शक्नुयात्। आत्मानमेव सर्वं चिन्तयति तादृशं मूर्ख जनम कोऽपि संतुष्टं कर्तुं न शक्नोति। विभूषणं मौनम पंडितानाम्, अपंडितानां विभूषणं मौनमस्ति, मौनधारणमस्ति। नहीं गणयति क्षुद्रो जंतु फल परिग्रह फलभूता। क्षुद्र मनुष्य है, क्षुद्र जीव है, परिग्रहस्य फलस्य निस्सारतां न गणयति। विवेक भ्रष्टानां भवति विनिपातः शतदुःखः। ये जीवाः, ये मनुष्याः विवेक भ्रष्टाः भवन्ति, विवेक शून्याः भवन्ति, येषां विवेकः नष्टः भवति। तादृशानां विवेक नष्टानां जनानां अनेक प्रकारेण शतमुखः, शत प्रकारेण शतधा विनिपातः भवति, पतनं भवति। विवेक शून्यानां पतनं अनेकधा भवति, अनेक प्रकारेण भवति। मूर्खस्य नास्ति औषधम्। यह जनः मूर्खः भवति तस्य औषधं नास्ति। कोऽपि मनुष्यः औषधं स्वीकृत्य विद्वान् भवितुं न शक्नोति। वाग्भूषणं भूषणं, वाक् एव वस्तुतः भूषणमस्ति, आभूषणमस्ति। सर्वविध आभूषणानि नश्यन्ति, किन्तु वाक् आभूषणं, वाग् स्वरूप आभूषणं, वाणी रूपी आभूषणं कदापि नष्टं न भवति। मृत्युपर्यन्तं मनुष्यस्य सहयोगं करोति वाग्भूषणं। विद्याविहीन पशु, विद्या रहितः जीवः पशुतुल्यः भवति। अतः सर्वै विद्यार्जनं करणीयम्। सत्संगति कथय किं न करोति पुंसां, कथय वद सत्संगति मनुष्याणां कृते किं न करोति। तत्र बहु उत्तमः श्लोकः वर्णितः अस्ति। अत्र जाड्यं धियो हरति सिञ्चति वाक्सत्यं, मानोन्नतिं दिशति पापं पाकरोति, चेतः प्रसादयति दिक्षुतनोति कीर्तिं, सत्संगति कथय किं न करोति पुंसां। बहु सम्यक् वर्णितं, वयं पठामः। प्रारब्धवुत्तमजना न परित्यजन्ति। उत्तम जनानां वर्णने कविना उक्तं यत् उत्तम जनाः कार्यं प्रारंभं कृत्वा न परित्यजन्ति, तस्य त्यागं न कुर्वन्ति। यावत् कार्य सिद्धि न स्यात्, यावत् कार्ये सफलता न स्यात्, तावत् पर्यन्तं कार्य त्यागं न कुर्वन्ति। न खलु वयस्तेजसो हेतु, आयुः तेजसः हेतु नास्ति, कारणं नास्ति। कश्चित् अल्पायु मध्ये भी विद्वान् भवितुं शक्नोति, कश्चित् वृद्धावस्थायामपि मूर्खः भवितुं शक्नोति। अतः तेजसः हेतु आयु न भवति। एतस्य उदाहरणम् आचार्य शंकरः अल्पायु मध्ये एव महान् तेजस्वी, महान् विद्वान् आसीत्। सर्वे गुणाः काञ्चनमाश्रयन्ति। वर्तमाने समये अनेके गुणाः सन्ति, ते सर्वे अपि गुणाः काञ्चनम् आश्रयन्ति, सम्पत्तिम् आश्रयन्ति, ऐश्वर्यम् आश्रयन्ति, स्वर्णोपरि आश्रिताः भवन्ति। नाना फलैः फलति कल्पलते इव भूमि अथवा विद्या। कल्पलता इव, कल्पलता समाना विद्या अनेक फलैः फलति, फलिता भवति। अर्थात यथा कल्पलता कल्पनाः पूरयति, कल्पना याः कल्पनाः सन्ति ताः सर्वाः अपि कल्पलता पूर्णां करोति। तत्समानमेव विद्या अपि अस्ति।
विद्या वस्तुतः कल्पलता एव अस्ति। यदि विद्वान् पुरुषः अस्ति तर्हि बालकाः, कोऽपि मनुष्यः विद्वत्ताबलात् सर्वविधम् ऐश्वर्यं सर्वविधकल्पनाः पूर्णाः कर्तुं शक्नोति। वारांगनेव नृपनीतिरनेकरूपा, बहु सम्यक् उक्तमस्ति। नृपनीति अर्थात राजनीति वारांगना इव अस्ति, अनेक स्वरूपशालिनी अस्ति। यदा राजनेतारः स्वार्थं भवति तर्हि निकटमागत्य विविधं याचन्ते, नाना प्रकारेण याचनां कुर्वन्ति, निवेदनं कुर्वन्ति, विनम्रतां प्रदर्शयन्ति। किन्तु यदा तेषां जयः भवति, यदा ते फलं लभन्ते, पश्चात् तेषां स्वरूपं भिन्नं भवति। अतः महाकविना बहु सम्यक् उक्तमस्ति, वारांगना इव भवति, गणिका इव भवति। वारांगना इत्युक्ते गणिका, वेश्या। वेश्या यथा भिन्न भिन्न स्वरूपं धारयति, भिन्न भिन्न प्रियेण सह, तथैव राजनीति अपि वारांगना इव अस्ति। अत्र बहु सम्यक् उपमा कृता अस्ति। सेवा धर्मः परमगहनो योगिनामप्यगम्यः। सेवा कार्यस्य महत्तात्र वर्णिता अस्ति कि योगी जनानां कृतेपि दुर्लभम् एतत् कार्यमस्ति। प्रिय विद्यार्थिनः, सर्वश्रेष्ठं कार्यमस्ति मानव सेवा, जनसेवा, दुःखी जनसेवा। राजनीतिकार्यं यदि सेवार्थं क्रियते तर्हि उत्तममस्ति, यदि सेवार्थं न स्वार्थाय क्रियते तर्हि समस्तमपि समाजं राष्ट्रं नाशयति। अतः सेवायाः बहु महत्तात्र वर्णिता अस्ति। मणिना भूषितः सर्पः किमसौ न भयङ्करः। अर्थात विद्वान् अपि यदि दुश्चरित्रे अस्ति, दुष्टः अस्ति, तर्हि सोऽपि भयङ्करः अस्ति। दुर्जनः परिहर्तव्यो विद्यया अलङ्कृतोऽपि सन् मणिना भूषितः सर्पः किम् असौ न भयङ्करः। मणिविभूषितः नागः अपि सर्पः अपि भयङ्करः तु भवति एव, भयप्रदायकः तु भवति एव। तथैव दुर्जनः विद्यासम्पन्नः अपि भवति, तदापि सः परित्यजेत्, परित्यागयोग्यः। स्वभाव एवैष परोपकारिणाम्। परोपकारी जनानां स्वभाव विषये अत्र बहु सम्यक् वर्णितम्। न निश्चितार्थात् विरमन्ति धीराः। धीरपुरुषाः निश्चित लक्ष्यात् पूर्वं विरामं न प्राप्नुवन्ति। यावत् निश्चितं लक्ष्यं न प्राप्नुवन्ति तावत् ते न विश्रमन्ति, विश्रामं न प्राप्नुवन्ति, न विरामं प्राप्नुवन्ति। मनस्वी कार्यार्थी न गणयति दुःखं न च सुखम्। यह मनस्वी भवति, कार्ये इच्छुकः भवति, सः दुःखं सुखं वा न गणयति। प्रत्येकमपि परिस्थितौ स्वकीयं कार्यं साधयति एव। शीलं परं भूषणम्। शास्त्रेषु बहु उक्तमस्ति, शीलं परं भूषणम्। चरित्रम् अस्माकं स्वभावः वा भवतु, चरित्रं वा भवतु, एतद् मनुष्यस्य परं भूषणमस्ति, उत्कृष्टम् आभूषणमस्ति। न्याय्यात् पथे प्रविचलन्ति पदं न धीराः। न्यायमार्गात् धीरपुरुषाः कदापि विचलिताः न भवन्ति। विधिरहो बलवान् इति मे मति। कवि वदति, मम मतानुसारं बलवान् अस्ति विधि। अरे विधीनां भाग्यं बहु बलवान् अस्ति। यद्भवति तद्भवत्येव, तत् अन्यथा कर्तुं न शक्नोति कश्चित्। रक्षन्ति पुण्यानि पुराकृतानि। प्राचीन काले, पूर्वकाले, पूर्वजन्मनि वा कृतानि विहितानि अस्माकं पुण्यानि, पुण्याचरणानि, सुकृतानि रक्षन्ति। विविध परिस्थितौ रक्षां कुर्वन्ति। व्यसने, दुर्भिक्षे, जले, विभिन्न पर्वत पतन काले, विभिन्न परिस्थितिषु पूर्वकाले कृतानि अस्माकं पुण्यकर्माणि अस्मान् रक्षन्ति एव। प्रायो गच्छति यत्र भाग्यरहितस्तत्रैव यान्त्यापदः। भाग्यहीनः पुरुषः यत्र यत्र गच्छति तत्र तत्र प्रायशः आपदः अपि यान्ति, आपदः अपि गच्छन्ति। दुर्भाग्यहीनः जनः छायां प्राप्तुं यदा वृक्षस्य अधोभागे गच्छति, उपरिष्टात् स्थूलाकारः कारं फलं निपतति, तस्य शिरोभग्नं भवति। अतः तत्र अस्ति कि भाग्यहीनः पुरुषः कुत्रापि गच्छेत् तत्रैव आपदः अपि तं जनं प्राप्नुवन्ति। लोकत्रयं जयति कृत्स्नमतं मिदं स धीरः। यह सह धीरः
भवति यः लोकत्रयं जयति, कृत्स्नं लोकत्रयं, संपूर्ण लोकत्रयं जयति, विजयं प्राप्नोति, सः एव धीरः अस्ति। सुखमसूनपि संत्यजन्ति सत्यव्रत व्यसनिनो न पुनः प्रतिज्ञाम्। सत्यव्रत व्यसनिनः, सत्य पालन कर्तारः, सत्यस्य व्रतस्य ये व्यसनिनः सन्ति, सत्य रूपी व्रतस्य ये व्रतपालने ये दृढा संकल्पिनः सन्ति, दृढ़ संकल्पं कुर्वन्ति, तादृशाः प्रतिज्ञां न त्यजन्ति, सुखं त्यक्तुं शक्नुवन्ति, असून् प्राणानपि त्यक्तुं शक्नुवन्ति, किन्तु स्वकीय प्रतिज्ञां न त्यजन्ति। सत्यपालकाः। डॉक्टर निरंजन साहू महोदयेन एतत् लिखितं बहु सम्यक् प्रकारेण संक्षिप्त रूपेण बहु सम्यक्तया सम्पूर्णमपि विषयम् अत्र महोदयेन प्रस्तुतम्। धन्यवादः महोदय। इदानीं वयं गत वीडियो मध्ये यत् पठितं तस्य पुनः अद्यतन वीडियो मध्ये यत् पठितं तस्य सामान्यप्रश्नानां चर्चां विधास्यामः। देवभाषा का अस्ति? अत्र प्रश्नः भवति संस्कृत भाषा। सर्वभाषा जननी का भाषा? संस्कृत भाषा। अस्यामेव भारतीय संस्कृते प्राणभूताः, भारतीय संस्कृते प्राणभूताः वेदोपनिषद रामायण महाभारत पुराणादय ग्रन्थाः कस्यां भाषायां संरचिताः विद्यन्ते? उत्तरमस्ति संस्कृत भाषायाम् एव। एवं लघु लघु बहवः प्रश्नाः वयम् इदानीं चर्चां कुर्मः। प्रश्नानां संस्कृत साहित्यं कतिविधम्? उत्तरं द्विविधम्, वैदिकं लौकिकं च। वेदोपनिषदः कस्मिन् साहित्ये समायान्ति? वेदोपनिषदः वैदिक साहित्ये समायान्ति। लौकिक साहित्यस्य काव्यस्य प्रारम्भः कस्मात् अभवत्? उत्तरमस्ति आदि कवि महर्षि वाल्मीकि रचितात् रामायणात्। अर्थात आदि कवि अस्ति महर्षि वाल्मीकिः, आदि काव्यमस्ति वाल्मीकि रचितं रामायणम्। काव्यं द्विविधम्। प्रश्नः भवति काव्यं कतिविधम्? उत्तरमस्ति काव्यं द्विविधम्। किं किं? दृश्यं श्रव्यं च। पुनः प्रश्नः भवति दृश्यं काव्यं किं भवति? दृश्यं भवति रूपकाणि उपरूपकाणि च, नाटकानि उपनाटकानि च, रूपक दशरूपकानि भवन्ति, तानि रूपकाणि पुनः तेषाम् उपरूपकाणि सर्वाणि अपि दृश्यकाव्यरूपेण गृह्यन्ते। श्रव्यकाव्यस्य उपभेदत्रयं किम्? प्रश्नः भवति श्रव्यकाव्यस्य उपभेदत्रयं किम्? उत्तरमस्ति गद्यं पद्यं चम्पू इति। पद्यकाव्यस्य उपभेदत्रयं किम्? उत्तरमस्ति महाकाव्यं खण्डकाव्यं गीतिकाव्यं च। महाकाव्यं किं नाम महाकाव्यम्? उत्तरमस्ति सर्गबद्धं महाकाव्यम्। उत्तरमस्ति महापुरुषचरितात्मकं महाकाव्यम्। खण्डकाव्यं मानवजीवनोचितम् एकदेशीय कथानक आधारितं दृश्यते। प्रश्नः अत्र भवितुं शक्नोति मानवजीवनोचितम् एकदेशीय कथानकाधारितं काव्यं किम्? उत्तरमस्ति खण्डकाव्यम्। गीतिकाव्यस्य उपभेदद्वयं किम्? प्रबन्धात्मकं मुक्तकं च। गीतिकाव्यस्य उपभेदद्वयं किम्? एकमस्ति प्रबन्धात्मकं, द्वितीयमस्ति मुक्तकम्। संस्कृते शतकग्रन्थाः कस्यां कोटौ समाविष्टाः सन्ति? कस्यां कोटौ आयान्ति? उत्तरमस्ति मुक्तक काव्यकोटौ। संस्कृते शतकग्रन्थाः मुक्तक काव्यकोटौ समाविष्टाः सन्ति। अग्निपुराणे उक्तमस्ति मुक्तकं श्लोक एवैक चमत्कार क्षमं सताम्। मुक्तकस्य परिभाषाया विषये उक्तमस्ति अग्निपुराणे मुक्तकं भवति तत् श्लोकः एकः एव
अर्थात एकः श्लोक एव चमत्कार क्षमं सतां सज्जनानां कृते चमत्कारम् उत्पादयितुं क्षममस्ति, समर्थ अस्ति। अर्थात एक श्लोक द्वारा एव यत्र सज्जनानां चमत्कारोत्पत्ति भवति, आनन्दानुभूति भवति, तद्भवति मुक्तकम्। स्पष्टं? तो मुक्तकस्य वैशिष्ट्यमस्ति यत्र एक श्लोकः एव, एकः एव श्लोकः चमत्कारक्षमः भवति। पुनः द्वितीयं उक्तमस्ति यत्र स्थैर्हृदयाह्लादलाधाः श्लोकाः सन्ति, स्थैर्हृदयानाम् आह्लादप्रदायकाः श्लोकाः विद्यन्ते, तत्काव्यं मुक्तकाव्यं कथ्यते। आचार्य आनन्दवर्धने ध्वन्यालोके उक्तमस्ति मुक्तक विषये, मुक्तकस्य परिभाषा विषये। तो प्रश्न भवति आचार्य आनन्दवर्धनेन ध्वन्यालोके का परिभाषा दत्ता, मुक्तकस्य का परिभाषा दत्ता, अथवा आचार्य वर्धनानुसारं मुक्तकं किम्? उत्तरमस्ति निरपेक्षेणापि येन रसचर्वणा क्रियते तदेव मुक्तकम्। पूर्व पर श्लोक निरपेक्ष द्वारा अपि येन रस उत्पत्ति क्रियते तदेव मुक्तकमस्ति। अर्थात मुक्तक काव्ये श्लोकाः पूर्वापर प्रसंगरहिताः रसास्वादनाय स्वतंत्र काव्यत्व क्षमाः भवन्ति। महाकवि भर्तृहरेः शतकत्रयं मुक्तक काव्यत्वं भजते। कीदृशं काव्यं? प्रश्ने भवति महाकवि भर्तृहरेः शतकत्रयं कीदृशं काव्यम्? उत्तरम् मुक्तक काव्यम्। इदानीं जीवन परिचयस्य सामान्य प्रश्नानां चर्चां कुर्मः। संस्कृत साहित्ये प्रसिद्धानां कालिदासादीनां कवीनां सदृशः अस्य कवेः जीवन परिचय विषये प्रामाणिकं किमपि न उपलभ्यते। तथापि अन्तः बाह्य प्रमाणानुसारं वक्तुं शक्यते यत् कवेः जीवनं राजकीय भोगैश्वर्य युक्तम् आसीत्। राजा आसीत्, अतः राजकीय भोग ऐश्वर्य युक्तम् आसीत्। वाक्यपदीयस्य मुक्तक श्लोकः मंगल श्लोकः कः? उत्तरमस्ति अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्ते अर्थभावेन प्रक्रिया जगतो यतः इति मंगल श्लोकः अस्ति। कदाचित् एवमपि प्रश्नः भवितुं शक्नोति अनादिनिधनं ब्रह्म इति श्लोकः कस्य मंगल श्लोकः? उत्तरमस्ति वाक्यपदीयस्य। अनंत चिन्मात्र मूर्तये इति श्लोकांशः कुत्र लिखितः अस्ति? तदेव अस्ति अनादि विधिनं नीतिशतके। तो एताभ्यां श्लोकाभ्यां कवि ब्रह्मवादी प्रतीयते। प्रश्नः भवितुं शक्नोति यत्र आचार्य भर्तृहरि, महाकवि भर्तृहरि ब्रह्मवादी कथमस्ति, कथं प्रमाणीक्रियते? तदा लिखितुं शक्यते किं वाक्यपदीयस्य मंगल श्लोके अनादिनिधनं ब्रह्म है और नीतिशतकस्य मंगल श्लोके अनंत चिन्मात्र मूर्तये। एताभ्यां द्वाभ्यां श्लोकाभ्याम् एतत् प्रतीयते यत् अयं कविः ब्रह्मवादी अस्ति। अस्य कवेः जीवनवृत्त विषये अनेकाः जनश्रुतयः प्रचलिताः सन्ति। तदनुसारं कविरयं मालवा प्रदेश निवासी क्षत्रिय आसीत्। प्रश्नः भवति किं देशवास्तव्यः महाकवि भर्तृहरि आसीत्? उत्तरमस्ति मालवा प्रदेश निवासी क्षत्रिय। पितुः नाम गंधर्वसेनः। प्रश्नः भवति महाकवेः भर्तृहरेः पितुर्नाम किम् आसीत्? उत्तरं गंधर्वसेनः। गंधर्वसेनस्य पत्नीद्वयम् आसीत्। पत्नीद्वयं कस्य आसीत्? गंधर्वसेनस्य। तयोः द्वौ पुत्रौ जातौ। गंधर्वसेनस्य कति पुत्राः आसन्? उत्तरं द्वौ। कवेः भर्तृहरेः पितुः नाम किं? गंधर्वसेनः। कति पुत्राः? द्वौ। किं नाम तयोः? एकस्य नाम अस्ति भर्तृहरि, विक्रमादित्यस्य। धाराधिपतेः पुत्री विक्रमादित्यस्य माता आसीत्। विक्रमादित्यस्य माता कस्य पुत्री आसीत्? धारा नगर्याः नृपस्य पुत्री आसीत्।
कालक्रमेण संतान रहित धारा नृपति स्वराज्यम विक्रमादित्याय प्रदातुम इष्टवान् परंतु विक्रमादित्य अग्रजाय भर्तृहरये राज्यम प्रदाय तस्य मंत्रित्वेन कार्यं कृतवान्। महाकवे कवि भर्तृहरि आसीत् तस्मै राज्यं कः प्रदत्तवान्? विक्रमादित्यः प्रदत्तवान्। अनुजः अग्रजाय राज्यं प्रदत्तवान्। राज्यं प्रदाय सः किं कार्यम् अंगीकृतवान्? मंत्रित्व कार्यम् अंगीकृतवान्। तस्य अमात्यः सञ्जातः। मालवा प्रदेशस्य राजधानी का आसीत्? उत्तरमस्ति धारानगरी। मालवा प्रदेशस्य राजधानी धारानगरी परिवर्त्य केन नाम्ना प्रसिद्धाभूत्? उज्जयिनी अभूत्। उज्जयिनी नाम्ना प्रसिद्धाभूत्। राजसत्तां प्राप्य भर्तृहरि विषयासक्तः जातः है। राजसत्तां प्राप्य भर्तृहरि कीदृशः जातः है? उत्तरमस्ति विषयासक्तः। विषयासक्तः कः सञ्जातः राजसत्तां प्राप्य? उत्तरं भर्तृहरि। एवम् अनेकधा लघु लघु प्रश्नाः भवितुं शक्नुवन्ति। भवन्तेऽपि एतेषां लघु लघु प्रश्नानां निर्माणं कृत्वा विषयं सरलं कर्तुं शक्नुवन्ति। एकदा प्रेयसी कथनेन कुपितः सन् विक्रमादित्यः राज्यात् बहिष्कृतवान्। कः बहिष्कृतवान्? कः बहिष्कृतवान् विक्रमादित्यं? भर्तृहरि। कं कृतवान्? विक्रमादित्यं। कथं? प्रेयसी कथनेन कुपितः सन्। आयुवर्धकं दिव्यं फलं केन प्रदत्तम्? ब्राह्मणेन यतिना वा। ब्राह्मणेन यतिना वा आयुवर्धकं दिव्यं फलं कस्मै प्रदत्तम्? भर्तृहरये प्रदत्तम्। भर्तृहरेः प्रियायाः नाम किम् आसीत्? पद्मा, अनंगसेना, पिंगला वा। भर्तृहरेः प्रेयस्याः नाम आसीत्, प्रियपत्न्याः नाम आसीत् पद्मा, पद्माक्षी, अनंगसेना, पिंगला वा। ये त्रीणि अपि नामानि तस्याः एव सन्ति। पद्माक्षाः अथवा अनंगसेनायाः अथवा पिंगलायाः प्रियतमः कः आसीत्? बलाध्यक्षः। बलाध्यक्ष अर्थात् सेनापति, सेनाध्यक्षः। बलपर्याय अस्ति सेनायाः। सः बलाध्यक्षोऽपि प्रेमिका वेश्यायै अयच्छत्। सः सेनापति अपि स्वकीय प्रेमिकायै वेश्यायै तत्फलम् अयच्छत्। कस्यै अयच्छत्? प्रेमिका वेश्यायै। वेश्या आसीत्। वेश्यायाः प्रेमी कः आसीत्? महाराजा भर्तृहरि। वेश्या तत्फलं कस्मै दत्तवती? वेश्या तत्फलं महाराजाय भर्तृहरये दत्तवती। सा चिन्तितवती यत् एतस्य उपयोगः मम क्षुद्रजीवने नास्ति। राजा यदि सुरक्षितः भविष्यति, दीर्घायु भविष्यति, सः प्रजाः पालयिष्यति। अतः सा वेश्या तत्फलं महाराजाय भर्तृहरये प्रदत्तवती। एवं समस्तमपि घटनाक्रमः बहु श्लोकेन बहु सम्यक्तया वर्णितः अस्ति। यां चिन्तयामि सततं मयि सा विरक्ता साप्यन्यमीच्छति जनं स जनोऽन्यसक्त अस्मत्कृते च परितुष्यति काचिदन्या धीक्तां च तं च मदनं च इमां च मां च। बहु सम्यक् उत्तमः मधुरः श्लोके अस्ति। अनन्तरं नृपः भर्तृहरि अनुजाय विक्रमादित्याय राज्यं समर्प्य वैराग्यं गृहीतवान्। अत्र प्रश्नः भवितुं शक्नोति, वैराग्यं कः गृहीतवान्? भर्तृहरि। भर्तृहरि कस्मै राज्यं समर्प्य वैराग्यं गृहीतवान्? उत्तरमस्ति अनुजाय विक्रमादित्याय। योगी गोरक्षनाथस्य शिष्यत्वं गृहीत्वा योग साधनां कः अकरोत्? उत्तरं भर्तृहरिः। प्रश्न पुनः कर्तुं शक्यते। भर्तृहरि कस्य शिष्यत्वं गृहीतवान्? उत्तरमस्ति योगी गोरक्षनाथस्य शिष्यत्वं गृहीतवान्। ततः भगिनीपुत्रेण गोपीचन्देन सह तीर्थानि भ्रमित्वा समाधौ लीनः कः सञ्जातः?
भर्तृहरि। भर्तृहरि केन सह तीर्थानि भ्रमित्वा समाधौ लीनः। उत्तरमस्ति गोपीचन्देन सह। गोपीचन्दः कः आसीत्? भगिनी पुत्रः आसीत्। एवं लघु लघु प्रश्नाः भवद्भिः अपि निर्मातुं शक्याः सन्ति। महाकवेः भर्तृहरेः काः रचनाः सन्ति प्रसिद्धाः? उत्तरम् नीतिशतकम्, शृङ्गारशतकम्, वैराग्यशतकम् च। व्याकरणशास्त्रस्य एकमस्ति वाक्यपदीयम्। शतके नीतिशतके कीदृशाः श्लोकाः विद्यन्ते? उत्तरमस्ति नीतिशतके लोकव्यवहारोपयोगिनः श्लोकाः विद्यन्ते। एवं अत्र अनेके लघु लघु प्रश्नाः भवितुं शक्नुवन्ति। वयं पुनः श्लोकानां व्याख्यां स्वीकृत्य भवतां समक्षम् उपस्थिता भवामः। तावत् सर्वेभ्यः नमो नमः। पुनः मिलामः।